अविधीयमानयोः विषये ज्ञातवन्तः। कृपया म्यूट् कुर्वन्तु। ह्यः वयं विधीयमान अविधीयमान विषये ज्ञातवन्तः। को नाम विधीयमानः, कश्च नाम अविधीयमानः इति। तो पुनः विधीयमान अविधीयमानयोः चर्चा अणुदित सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे आसीत्। तच्च सूत्रं सवर्णग्राहकं भवति। किं करोति तत् सूत्रं? सवर्णं गृह्णाति। सवर्णसंज्ञा येषां जाता तेषां वर्णग्रहणेन ग्रहणं कारयति अणुदित सवर्णस्य च प्रत्ययः। इदानीं केनचित् पृष्टं यत् कुचु टुतु पु एतेषाम् उदितत्वं केन उद्यते, एते उदिताः इति कथं ज्ञायते? अत्रैव पंक्ति लिखिता वर्तते। लघुसिद्धान्तकौमुद्यां वयं गतकक्षायां पठितवन्तः अपि आसन्। कुचु टुतु पु एते उदिताः। वयं एतत् कुचु टुतु पु एते उदिताः इति अत्रैव पंक्तिः वर्तते। तो अद्य वयं एकाम् अपरां संज्ञां पठिष्यामः। का च सा संज्ञा इति चेत् संहिता संज्ञा। का संज्ञा वर्तते? संहिता संज्ञा। संहिता संज्ञा दृश्यते खलु? संहिता संज्ञा। संहिता संज्ञा विधायकं सूत्रं किम्? परः सन्निकर्षः संहिता। इत्युक्ते संहिता एका संज्ञा वर्तते व्याकरणशास्त्रे। कि का नाम संहिता इति एतत् सूत्रम् अस्मभ्यं ज्ञापयति। परः सन्निकर्षः संहिता इति। अत्र संहिता इति संज्ञा वर्तते। पुनः परः सन्निकर्षः एष खण्डः संज्ञिखण्डः वर्तते। संज्ञिखण्डः वर्तते। संहिता संज्ञा अस्ति, परः सन्निकर्षः इति संज्ञी वर्तते। पुनः अस्य अर्थः कः इति कश्चन विचारविषयः। तो अत्र पदद्वयम् अस्माभिः दृश्यते। कीदृशं पदं दृश्यते? पदद्वयं दृश्यते। एकं पदं परः इति, अपरं च सन्निकर्षः इति। सन्निकर्षः इत्यस्य शाब्दिकः अर्थः भवति सामीप्यम्। सामीप्यम् कः अर्थः भवति? सन्निकर्ष शब्दस्य सामीप्यम्। पुनः सन्निधिः इत्यपि शब्दः सन्निकर्षाय एव प्रयुज्यते। सन्निधिः। सामीप्यम् एव समीपता इति अपि वक्तुं शक्यते। समीपता। पुनः कः शब्दः अस्य कृते? पार्श्वम् इत्यपि वक्तुं शक्नुमः। सरलातिसरलभाषायां पार्श्वम्। पार्श्वम् इत्युक्ते नैकट्यं, निकटता। निकटता। द्रष्टुं शक्यते भगिनि। एते अर्थाः भवन्ति कस्य? सन्निकर्ष शब्दस्य। सन्निकर्षस्य को अर्थः इति चेत् सामीप्यमपि वक्तुं शक्नुमः, सन्निधिः अपि वक्तुं शक्नुमः, पार्श्वमपि वक्तुं शक्नुमः, निकटता अपि वक्तुं शक्नुमः, अथवा नैकट्यम्। अस्तु। तो सन्निकर्ष शब्दस्य सामीप्यम् इत्यर्थः। अन्ये पर्यायवाचि शब्दाः एतस्य। पुनः परः शब्दस्य को अर्थः इति चेत् पर शब्दः एकम् एतत् अस्माकम् एकः ग्रन्थः अस्ति। कः ग्रन्थः इति चेत् अमरकोश नामकः ग्रन्थः अस्ति। कः ग्रन्थः अस्ति? अमरकोशः। यथा डिक्शनरी भवति खलु अस्माकं, तादृशम् एव संस्कृतस्य डिक्शनरी भवति अमरकोशः इति। अमरकोशः कः? अमरकोशः भवति संस्कृतशब्दानां डिक्शनरी एकः। तो तत्रैव प्रायः शब्दानाम् अर्थनिर्देशः कृतः भवति। यः च अर्थः तत्र निर्दिष्टः भवति
स अर्थः प्रामाणिकः वैयाकरणैः अङ्गीक्रियते। तो परः शब्दस्य कृते तत्र उक्तमस्ति दूरानात्मोत्तमा पराः, दूरानात्मोत्तमा पराः। इति तत्र उक्तमस्ति एवमेव। तो अत्र उत्तम शब्दः अपि अस्ति। कः शब्दः अस्ति? उत्तम। अयमेव अर्थः परशब्दस्य अत्र गृह्यते। उत्तम अर्थात् परः। परः इत्यस्य को अर्थः? उत्तमः। उत्तमः इत्यस्य कृते वयं श्रेष्ठः वक्तुं शक्नुमः वा? उत्तमः यः भवति सः श्रेष्ठः अपि भवति। श्रेष्ठः। अतः परशब्दस्य को अर्थः जातः इदानीम्? उत्तमः श्रेष्ठः वा। यथा एकम् उदाहरणं पश्यामः, परशब्दघटितम्। एतत् वयं सर्वेपि प्रायः गीतायाः श्लोकं श्रुतवन्तः। कृष्णात् परम् एतत् भागवतस्य अस्ति प्रायः, गीतायाः मधुसूदन महोदय। अस्तु, मधुसूदन सरस्वती महोदयस्य एकः श्लोकः वर्तते। तत्र एकः खण्डः अस्माभिः दृश्यते, कृष्णात् परं किमपि तत्त्वम् अहं न जाने। अर्थात् कृष्णात् श्रेष्ठः कश्चन तत्त्वं, किञ्चन तत्त्वं मया न ज्ञायते इति। अतः तत्रापि परशब्दः श्रेष्ठार्थे एव प्रयुक्तः वर्तते। अतः एभिः प्रमाणैः एतत् अमरकोशे एषा पङ्क्ति लिखिता। पुनः एतस्य प्रयोगः तत्र वयं दृष्टवन्तः, कृष्णात् परं किमपि तत्त्वम् अहं न जाने। तो परशब्दस्य श्रेष्ठार्थः प्रचलितः। तो अस्तु, तर्हि एतावता किम् आगतं? श्रेष्ठः सन्निधिः। यतोहि श्रेष्ठशब्दः श्रेष्ठा सन्निधिः भविष्यति, तर्हि श्रेष्ठा सन्निधिः संहिता अथवा श्रेष्ठं सामीप्यं संहिता इति वक्तुं शक्नुमः। तो इदानीम् एतत् मार्जयामः किञ्चित्। अथवा उत्तमः उत्तमं सामीप्यं संहिता इति वक्तुं शक्नुमः, यतोहि एतस्यैव अर्थः अयमस्ति। पुनः उत्तमा सन्निधिः संहिता इति वक्तुं शक्नुमः। पुनश्च उत्तमं पार्श्वं संहिता इत्यपि वक्तुं शक्नुमः। पुनश्च उत्तमम् अथवा श्रेष्ठा समीपता संहिता इत्यपि वक्तुं शक्नुमः। पुनः किम् अस्ति? एतत् व्याकरणशास्त्रमस्ति। अत्र केषां प्रयोगः क्रियते चेत् वयं शब्दानां साधुत्वं निश्चिनुमः। तो शब्दानाम् एव अत्र सिद्धिः क्रियते। किं क्रियते व्याकरणशास्त्रे? व्याकरणशास्त्र में शब्दों की सिद्धि की जाती है, शब्दों की निष्पत्ति की जाती है, शब्दों को शुद्ध अशुद्ध कैसे प्रयोग, उसका शुद्ध प्रयोग कैसे बने, इसकी प्रक्रिया बताई जाती है। तो एतत् शास्त्रं शब्दशास्त्रं वर्तते। तो शब्दानाम् उत्तमं सामीप्यं, शब्दानाम् उत्तमं सामीप्यं संहिता इति सामान्येन इदम् आयाति। किन्तु शब्दानां सामीप्यं चेत् शब्देषु किं भवति? वर्णाः भवन्ति। अयं शब्दः अस्ति एकः, अयं शब्दः अस्ति। तो अनयोः सामीप्यम् अस्ति चेत् अनयोः वर्णयोः सामीप्यं खलु। जब हम कहते हैं कि शब्दों की समीपता, शब्दों का सामीप्य जब हम कहते हैं तो शब्दों में क्या होता है? वर्ण रहते हैं। शब्द वर्णों से ही तो बनता है। तो वर्णों का ही आपस में सामीप्य लिया जाता है। किनका सामीप्य लिया जाता है? वर्णों का सामीप्य लिया जाता है। तो वयम् एवं वक्तुं शक्नुमः, वर्णानाम् उत्तमः
उत्तमं सामीप्यम् इति वक्तुं शक्नुमः। एवम् अन्वयः कर्तुं शक्यते। वर्णानां श्रेष्ठं सामीप्यं, वर्णानां श्रेष्ठा सन्निधिः संहिता, वर्णानां श्रेष्ठं पार्श्वं संहिता इति वक्तुं शक्नुमः। वर्णानां श्रेष्ठा निकटता संहिता इति अस्माभिः वक्तुं शक्यते खलु कि वर्णों का जो श्रेष्ठ सामीप्य है, सर्वोत्तम सामीप्य है, वही संहिता कहा जाएगा। तो वर्णानां श्रेष्ठं सामीप्यं किं भवितुम् अर्हति? वयं किंचित चिन्तयामः कि वर्णों का सर्वोत्तम सामीप्य क्या हो सकता है। सामीप्य सर्वोत्तम कब होगा? जब सामीप्य बहुत अधिक हो, अत्यंत हो, है ना। सर्वोत्तम, जब सामीप्य सर्वोत्तम तभी लिया जाएगा जब वो अत्यंत निकट हो, तभी तो सामीप्य सर्वोत्तम कहा जाएगा। जब कोई वस्तु दूर दूर हो जाएगी तो उसमें सामीप्य श्रेष्ठ नहीं कहा जाएगा, उसका सामीप्य अनुत्तम होगा, है ना। कैसा होगा? अनुत्तम सामीप्य होगा, दूर दूर रहने वाली वस्तुओं की, है ना। तो श्रेष्ठ सामीप्य तभी लिया जाएगा जब वो सामीप्य अत्यंत समीपता हो, तभी वो श्रेष्ठ समीपता कही जाएगी। इसी आधार पर यहाँ पर शब्द का हमको अर्थ समझाने के लिए अत्यंत ये अर्थ दे दिया गया है। यहाँ पे पर शब्द का इसीलिए हमने अत्यंत अर्थ लिया है। अत्यंत, अत्यंत को ही कहते हैं अतिशय। क्या कहते हैं? अतिशय। अत्यंत के लिए ही क्या शब्द प्रयोग होता है? अतिशय। तो वर्णों का अतिशय सामीप्य संहिता कहा जाता है। एवं प्रकारेण पर शब्दस्य अर्थः तु श्रेष्ठः, किंतु सामीप्यस्य श्रेष्ठता तदानीमेव भवितुम् अर्हति यदा सा समीपता अत्यन्तं भवेत्। इत्युक्ते अधिकं सामीप्यम्, अत्यधिकं सामीप्यं भवति चेत् सामीप्यं श्रेष्ठः इति वक्तुं शक्यते अस्माभिः। तो इसलिए हमने यहाँ पे पर शब्द का अर्थ अत्यंत ये किया है। अर्थ की स्पष्टता के लिए अत्यंत ये अर्थ किया है। तो एवं प्रकारेण अस्माकं सूत्रार्थः आयाति वर्णानाम् अतिशयितः। अतिशय इति अत्यन्तस्य कृते वयं वक्तुं शक्नुमः। तो वर्णानाम् अतिशयितः सन्निधिः संहिता। एतद् एव ग्रन्थे अपि लिखितं। वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात्। अर्थात वर्णानाम् अत्यन्तं सामीप्यं संहिता संज्ञः स्यात् इति अस्य अर्थः बोध्यः। का अर्थः जातः? वर्णानाम् अत्यन्तं सामीप्यं संहिता संज्ञः स्यात्। संहिता इति संज्ञा वर्तते, अतः पुनः वर्णानाम् एतद् एव किंचित् भाषान्तरैः उद्यते। वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात्। वर्णानाम् अतिशयितः सन्निधिः इत्युक्ते अत्यधिकः सन्निधिः, अत्यधिकं सामीप्यम्। एषः अस्माकं सूत्रार्थः जातः। अवबुद्धः वा? आम्, अवगतम्। अस्तु। का अर्थः जातः? वर्णानाम् अत्यन्तं सामीप्यं संहिता संज्ञा स्यात्। संहिता संज्ञा अस्ति। संहिता संज्ञा। अस्तु। तो एतत् वर्णानां सामीप्यम् इदानीं कीदृशम् अपेक्षितम्, एषः अपि विचारविषयः। यतोहि वयं पार्श्वे पार्श्वे लिखामः, सा संहिता भवति वा? यथा एतत् लिखितं खलु, एतत् अहं किञ्चित् इतोपि पार्श्वे लिखामि चेत् संहिता भवति वा? अथवा अत्र अ इत्यनन्तरं त अस्ति लिखितम्, अत्यन्तं समीपं, सा संहिता वा? न, सा संहिता न।
अत्र लेखनकृतं सामीप्यं न गृह्यते। कीदृशं सामीप्यम् अत्र गृह्यते चेत् अत्र उच्चारणकृतं सामीप्यं गृह्यते। कीदृशं सामीप्यं गृह्यते? उच्चारणकृतं सामीप्यं। वयं यदा वर्णान् अत्यन्तं समीपं समीपम् उच्चारयामः, यथा त्य अस्ति, तकारानन्तरं यकारः, तो त्य इत्यनयोः उच्चारणं इत्युक्ते अत्यन्तं समीपम् अस्ति। तो एवम् एव यथा वयम् उच्चारयामः विद्या आलयः, तो अत्र कश्चन भेदः अस्ति द्वयोः उच्चारणे, सामीप्यं तथा नास्ति। किञ्चित् एतत् तस्य विभागः अस्ति, मध्ये गैप् वर्तते। तो यदा वयं अवरुद्ध्य उच्चारयामः, यथा विद्या अस्ति, पुनः किञ्चन कालानन्तरम् आलयः इति उच्चारयामः, तदा संहिता नोच्यते। कदा उच्यते? विद्यालयः। विद्यानन्तरम् आलयः उक्तः खलु, विद्यालयः। अत्र भेदः न प्रतीयते, द्वयोः भेदः न प्रतीयते, कदा विद्या इति उच्चरितः, कदा आलयः इति उच्चरितः। तो एवमेव यदा उच्चारणकृतं सामीप्यं भवति तदा संहिता इत्युच्यते। पुनः संहितायाः विषये एव संधि आदि कार्याणि भवन्ति। कानि कार्याणि भवन्ति? संधि आदि कार्याणि भवन्ति। यथा विद्यालयः इति झटिति उच्चरितवती चेत् दीर्घसन्धि जाता खलु, स्वयमेव विद्यालयः इति निर्गतः। एष एव अभिप्रायः सूत्रस्य अस्य। यत्र संहिता संज्ञा भवति, इदानीं वयं संधि प्रकरणं पठिष्यामः संज्ञा प्रकरणानन्तरं। तत्र बहुत्र वयं द्रक्ष्यामः संहितायाः विषये, संहितायां विषये इति पश्यामः वयं। तो एषा एव संहिता तत्र वर्तते। का संहिता वर्तते? एषा एव संहिता वर्तते, या अहम् इदानीम् उक्तवती। वर्णानाम् उच्चारणकृतम् अत्यन्तं सामीप्यं यदा भवति तदा एव सन्धिकार्यम् इति तत्र अभिप्रायः। अस्तु, तर्हि संहिता संज्ञा जाता। कश्चन प्रश्नः वा? अस्तु, अग्रे चलामः तर्हि। महोदय, आं वदन्तु कृपया। उदाहरणं किं भविष्यति? उदाहरणम् अहम् इदानीं दर्शितवती न, विद्या आलयः। अत्र अत्यन्तं सामीप्यं नास्ति वर्णानां। पुनः विद्यालयः इति उच्चारयामः चेत् अत्यन्तं सामीप्यम् अस्ति, अतः दीर्घसन्धि जाता। तथैव भानु उदयः इति वदामः चेत् तत्र अत्यन्तं सामीप्यं नास्ति, परः सन्निकर्षः नास्ति, अतः तत्र सन्धि न जाता। पुनः भानुदयः इति वदामः, भानु उदयः इति वदामः चेत् गैप् भवत्येव, किन्तु भानुदयः इति वदामः चेत् द्वयोः मेलनं भवति, अत्यन्तं सामीप्यं भवति, अतः दीर्घ जायते एव तत्र। तथैव रामालयः, राम आलयः इति वयं झटिति उच्चारयामः, यथा यदि अपि अस्ति, एतत् झटिति उच्चारयितुं प्रयतन्तु कृपया, तो यद्यपि एव निर्गमिष्यति। तो तदेव अस्ति, संहिता यदा भविष्यति, उच्चारणकृतम् अत्यन्तं सामीप्यं भविष्यति, तदा संधि आदि कार्याणि भवन्ति। एतस्य वयम् उच्चारणे उदाहरणं द्रष्टुं शक्नुमः। लिखित्वा अस्य उदाहरणं दर्शयामि तद् उचितं न। अस्य उच्चारणे नैव, लिखित्वा एकम् उदाहरणं द्रष्टुं शक्नुमः, किन्तु तस्य उच्चारणम् एव संहितायाः उदाहरणं भविष्यति। यथा रामायणम् अस्ति, यद्यपि अस्ति खलु, यदि अपि उच्चारयामः चेत् तत्र मध्ये व्यवधानं भवत्येव। यद्यपि एवम् उच्चारयन्तु झटिति चेत् यद्यपि इति निर्गमिष्यति। तदेव उदाहरणं भवति संहितायाः। अस्तु, अग्रे चलामः तर्हि। जी, अग्रे चलामः। अवबुद्धं खलु? अस्तु, अस्माकम् अग्रिमा संज्ञा अस्ति संयोगसंज्ञा। का संज्ञा अस्ति? संयोगसंज्ञा। संयोगसंज्ञा विधायकं सूत्रं भवति हलोऽनन्तराः संयोगः।
हलोऽनन्तराः संयोगः। अस्तु, अत्र पदत्रयम् अस्ति। कति पदानि सन्ति अत्र? संयोगः इति संयोगः। आम्, संयोगः इति संज्ञाबोधकं पदम्। संज्ञाबोधकं पदं प्रथमा एकवचनान्तं। पुनः हलः, हलः इति अपरं पदम्। अनन्तराः, अनन्तराः इति द्वितीयं पदम्। एतत् हल शब्दस्य प्रथमा बहुवचनस्य रूपमस्ति, हलः इति। कुत्रत्यं रूपमिदं? प्रथमा बहुवचनान्तस्य। तथैव अनन्तराः इत्यपि प्रथमा बहुवचनान्तं रूपमस्ति। तो एवं प्रकारेण हलः अनन्तराः संयोगः इति अस्माकम् आगतम्। पदानि इदानीं पदत्रयम् अस्मिन् सूत्रे, हलः अनन्तराः संयोगः। तो हलः इति एतत् वयम् एवमपि वक्तुं शक्नुमः, अनन्तराः हलः संयोगसंज्ञः इति सूत्रार्थः सामान्येन आयाति। इदानीं हल अस्माभिः ज्ञायते खलु, हल प्रत्याहारः सर्वैः ज्ञायते खलु। कश्चन स्वेच्छया वदेत् हल प्रत्याहारः कुतः आरभ्य कुत्र पर्यन्तं भवति, कहाँ से कहाँ तक। माहेश्वर सूत्र है हमारे पास, उसमें किस वर्ण से लेकर कहाँ तक हम हल प्रत्याहार लेते हैं? कृपया कोई स्वेच्छया बताएं। हाँ, बहु सुंदरम। हयवरट् इति सूत्रस्थ हकारेण सह हल इति सूत्रस्थ लकार पर्यन्तं हल प्रत्याहारः गृह्यते। तो हल अस्माभिः ज्ञायते अत्र। अस्तु, पुनः संयोगः इति संज्ञा वर्तते। का संज्ञा? संयोग संज्ञा अत्र वर्तते। संयोगः संज्ञा अस्ति। पुनः एकः शब्दः नूतनः प्रतीयते, अनन्तराः इति। अस्तु, कः शब्दः? अनन्तराः इति। अस्यैव अर्थविचारः अस्माभिः करणीयः। अनन्तराः, न विद्यमानं, न अन्तरम् अनन्तरं, न अन्तराः अनन्तराः इति अस्य पदच्छेदः भवितुम् अर्हति। न अन्तराः अनन्तराः, एतत् न अन्तराः इति नय समासः अत्र वर्तते। कः समासः अस्ति? नय समासः। इत्युक्ते अन्तराः, अन्तरः इत्यस्य अर्थः भवति व्यवधानम् इति। अन्तरं व्यवधानम्, अन्तरं व्यवधानम्। अन्तरं किं भवति? व्यवधानम्। तो न विद्यते अन्तरं येषां ते अनन्तराः इति अस्य अर्थः भवति। कः अर्थः भवति? न विद्यते, न विद्यते अन्तरं येषाम्, अत्रापि बहुव्रीहि समासः, ने घटित बहुव्रीहि समासः वर्तते अत्र इति वक्तुं शक्नुमः। यतोहि अन्य पदार्थः हल इति अत्र प्राधान्यं भजते। न विद्यते अन्तरं येषां ते अनन्तराः इति। अस्तु, न विद्यते अन्तरं व्यवधानं येषां ते अनन्तराः इति। तो केषां व्यवधानाभावः अत्र भवेत् इति चेत् हलः अत्र व्यवधानाभावः अपेक्षितः। अर्थात् न विद्यते अन्तरं व्यवधानं येषां हलां ते अनन्तराः, ते अनन्तराः। तो अनन्तराः हलः संयोगसंज्ञः भवन्ति।
अनन्तराः हलः किं भवन्ति? संयोगसंज्ञा भवन्ति। पुनः अत्र वयं किञ्चित् पश्यामः यत् परः सन्निकर्षः संहिता इत्यत्रापि निकटता एव अपेक्षिता आसीत्, अन्तरं तत्रापि नासीत्। तो तस्य तु संयोगसंज्ञा कृता, एतत् संहिता संज्ञा कृता। पुनः अत्र हलाम् अन्तराभावस्य व्यवधानाभावस्य संयोगसंज्ञा क्रियमाणम् अस्ति। तो द्वयोः मध्ये एकः भेदः तु एष अस्ति यत् परः सन्निकर्षः संहिता इत्यनेन या संज्ञा क्रियते सा उच्चारणकृतं तत्र अपेक्षितं भवति। इत्युक्ते उच्चारणकृतं तत्र सामीप्यम् अपेक्षितं भवति। अत्रापि उच्चारणकृतम् एव भवति, किन्तु अस्य लेखनेनापि वयं प्रकटीकरणं कर्तुं शक्नुमः। अनन्तरं करिष्यामः, तत् चिन्ता नास्ति। यदा आयास्यति न समासः तदा बोधयिष्यते। अस्तु, तो न विद्यते अन्तरं व्यवधानं येषां ते अनन्तराः अनन्तराः हलः संयोगसंज्ञः भवन्ति इति सूत्रार्थः फलितः। तो अस्य किम् अस्ति, यत्र एतस्य अयमर्थः आगतः यत्र हलवर्णानां यदा अन्तरं व्यवधानं हलवर्णेषु यदा व्यवधानं न भवति तदा तस्य संयोगसंज्ञा क्रियते। इदानीं व्यवधानं कस्य भवति इति वदन्तु। एतत् अहं मदीयः किमपि अस्ति इत्युक्ते एका जातिः अस्ति, यथा मनुष्यः अस्ति, मनुष्याः सन्ति। तो वयं वक्तुं शक्नुमः वा कि अत्र व्यवधानम् अस्ति कस्यचित्? यथा अस्माकं गृहेषु प्रकोष्ठाः भवन्ति, प्रकोष्ठाः भवन्ति गृहेषु। तो गृहेषु प्रकोष्ठयोः मध्ये व्यवधानं कस्य? भित्तिः भवति मध्ये। तो भित्तिः व्यवधायकं भवति। भित्तिः किं करोति? व्यवधानं जनयति। तो प्रकोष्ठाः किं भवन्ति? रिक्तस्थानं प्रकोष्ठः इत्युच्यते। पुनः भित्तिः विजातीया अस्ति, इत्युक्ते रिक्तस्थान से अलग कुछ एक दीवार जैसी चीज है जो व्यवधान पैदा करती है। एवं एव व्यवधानं सर्वतैव विजातीयस्य भवति। व्यवधानं कस्य भवति? विजातीयस्य। सजातीय का कभी व्यवधान नहीं लिया जाता। जैसे हम अच कहेंगे, है ना, अच से व्यवहित अच नहीं कहा जा सकता, क्योंकि अच समुदाय जो है वो सजातीय है। अच से व्यवहित अच कभी नहीं हो सकता। अच से भेद किया हुआ अच, अच से विभाजित अच नहीं हो सकता, क्यों? अपितु व्यवधान जो है वो सर्वतैव विजातीय का होता है। जैसे हमने कुछ किताबें रखी, 10 किताबें हमने रखी और बीच में एक पेन रख दिया, तो हम कहते हैं अरे अरे ये पेन कहाँ से आ गया, इसका व्यवधान हो गया, यहाँ हटाओ इसको। तो विजातीय का व्यवधान लिया जाता है। जैसे समान समूह का व्यवधान नहीं लिया जाता। पुस्तक अगर इकट्ठे रखे हैं तो वो व्यवहित नहीं कहे जाएंगे, लेकिन पुस्तक के साथ आप पेन भी मिला दीजिए, पेंसिल भी मिला दीजिए, कपड़े भी मिला दीजिए, तो वो व्यवधान है। विजातियों का पुस्तकों में व्यवधान है, ऐसा कहा जा सकता है। जैसे ये 2 चौक हैं, है ना, ये दोनों चौक हैं, तो हम इसको व्यवधान नहीं कहेंगे, ये तो चौक है ही। लेकिन जब बीच में मार्कर डाल देंगे तो कहेंगे हाँ ये 2 चौक के बाद एक मार्कर का व्यवधान है। तथैव हलवर्णानां व्यवधानं कदा भवति इति चेत् यदा मध्ये हलवर्णः भवति तदा तु हलवर्णाः एव सन्ति इत्येव वदिष्यते। यथा म य त इति अस्ति, एतस्य लेखनम् एतत् सार्थकं नास्ति, केवलम् उदाहरणम् एव वक्तुम् अहं प्रयते। एकम् उदाहरणं स्पष्टीकर्तुम् इच्छामि संयोगस्य। किं लिखितं मया? म पुनः य पुनः त। एनमेव कथं लेखितुं शक्नुमः? म्यत्। तो अत्र मध्ये हलवर्णाः एव सन्ति, अत्र तो हलवर्णाः सन्ति इति वयं वदिष्यामः। अत्र व्यवधानं कस्यचिदपि नास्ति, किन्तु मध्ये
यदि इ उ एवं व्यवधानं भविष्यति चेत् एतत् कथं लेखिष्यते? नि उ एवं किमपि तो एवं लेखिष्यते। तो अत्र व्यवधानम् अस्ति इति वदिष्यामः वयं, यतोहि हलवर्णानां मध्ये इ उ इत्यादीनाम् अचवर्णानां व्यवधानम् अस्ति। तो अनन्तराः हलः संयोगः। यदा अव्यवहिताः हलवर्णाः भविष्यन्ति तदा एव संयोगसंज्ञा तेषां भविष्यति। तो एतद् एव उक्तं, व्यवधानं तु अज्भिः एव सम्भवति, यतोहि वर्णेन तु सादृश्यम् अपेक्षत एव। अत एव सूत्रार्थे लिखितम् अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः इति। इत्युक्ते अज्भिः अचवर्णैः अव्यवहिताः, अज्भिः अव्यवहिताः सन्ति खलु, अचवर्णाः न सन्ति मध्ये। तो अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः इति अस्माभिः ज्ञेयम्। एतस्य कांश्चन उदाहरणानि कानिचन वयं पश्यामः। एतत् पश्यन्तु, अहं कानिचन उदाहरणानि लिखितवती अस्मि अत्र। पूर्वं कः प्रयोगः अस्ति? पतञ्जलिः। कः प्रयोगः? पतञ्जलिः इति शब्दः वर्तते। अत्र प त इत्यनयोः मध्ये अकारस्य व्यवधानं वर्तते। कस्य व्यवधानम् अस्ति? अकार इन दोनों के बीच है। प और त इन दोनों व्यंजनों के बीच में अ है, क्योंकि प में अ संयुक्त है। पुनः त और य के बीच में भी अ है। ये अ का व्यवधान यहाँ भी है, क्योंकि यहाँ भी अच है। किंतु य और ज के बीच में कोई व्यवधान नहीं है। इन दोनों के मध्य कोई अजवर्ण नहीं है। यहाँ कैसा है? य और ज। यद्यपि ज के बाद तो अ है, किंतु य और ज के बीच में कोई भी अचवर्ण नहीं है यहाँ। इसलिए य और ज ये संयुक्त है, इन दोनों की संयोग संज्ञा होगी। तथैव कन्या शब्द अस्ति। अत्र नकार यकारयोः मध्ये अच वर्णः नास्ति, अतः न यह संयोग कहा गया। इसीलिए हम संयुक्ताक्षर कहते हैं। हमने बहुत बार प्रयोग सुना है ना, संयुक्ताक्षर लिखा है यहाँ पे। ये द ध संयुक्त है, वृद्ध शब्द में द ध संयुक्त है, ये हमने कहा ना। तो ये संयुक्त शब्द हमें यही सूत्र बता रहा है, हलोनंतराः संयोगः, कि जब हल वर्णों के बीच में अच का व्यवधान ना हो तो उसको आप किस शब्द से कहेंगे? संयोग शब्द से कहेंगे। इसलिए हम कहते हैं ये संयुक्त प्रयोग है, यहाँ पे संयुक्त अक्षर है इसके बीच में। तो तथैव कन्या आम वदन्तु कृपया। वर्णानां यत्र अभावो भवति तत्र संयोगसंज्ञा स्यात्। नहीं, तथा न वक्तुं शक्नुमः, यतोहि अचवर्णानाम् अभावः तु सर्वत्र अस्ति। अहम् इदानीम् एतत् पादपं स्थापितवती, अत्र अचवर्णस्य अभावः नास्ति वा? अस्ति खलु? अचवर्णः अस्ति वा अत्र? नास्ति। तथैव अस्यां पेटिकायाम् अचवर्णः अस्ति वा? नास्ति। तो अचवर्णस्य अभावः संयोगः इति वक्तुं न शक्यते। अपितु अज्भिः अव्यवहितः हल् यत् एवं वक्तुं शक्नुमः, हल वर्णेषु यत्र अचवर्णस्य अभावः, एवं वक्तुं शक्नुमः, एवं वक्तुं शक्यते। किन्तु सामान्येन तत् कदापि न वक्तव्यम् अजवर्णानाम् अभावः संयोगः। हल वर्णेषु यत्र अचवर्णानाम् अभावः, हल वर्णयोः मध्ये एवमपि वक्तुं शक्यते, हल वर्णयोः मध्ये यत्र अचः व्यवधानाभावः, अचः अभावः, तत्र संयोग संज्ञा भवति, सत्यं। पुनः कात्यायनः अस्ति, अत्र कयोः वर्णयोः संयोगः स्वेच्छया कश्चन वदेत्? त य, इनका संयोग है यहाँ पे। कृत्यम, कृत्यः, कृत्यम, तो अत्र कस्य संयोगः? कश्चन अन्यः वदेत् पुस्तकम् इत्यत्र कस्य संयोगः? बहु सुन्दरम्। पुनः अनन्तरम्, अनन्तराः वयं पठितवन्तः इदानीं।
तो अनन्तराः इति शब्दं स्वयमपि पश्यन्तु, अत्र कयोः संयोगः वर्तते वदन्तु कृपया। न आम् सत्यं, तो न त इत्यनयोः संयोगः वर्तते। अस्तु, संयोगः अवबुद्धः खलु, एतस्य अग्रे प्रयोगः भविष्यति। यदा तत्र तत्र स्थलम् आयास्यति तदा अहम् अस्य पुनः उल्लेखं करिष्यामि तत्र। इदानीम् अग्रे चलामः। पुनः अस्माकं आम् वदन्तु कृपया। तो ये शब्द है ना हलह, उसमें कौन सी विभक्ति है? ये प्रथमा का बहुवचन है। हल शब्द जो है ये हलंत शब्द है। ल यहाँ पे हलंत है, इत्युक्ते एवम् अस्ति। हल अस्य रूपं चलति हल हलौ हलः। तो ये प्रथमा का बहुवचन है ये, ठीक। वैसे ही अनंतराः ये भी प्रथमा का बहुवचन है। तो आगे की संज्ञा आम वदन्तु। अत्र संयोग का डेफिनेशन भवति। संयोग का डेफिनेशन एतदेव भवति। व्यवधान एतत् सामान्येन एकं तु डेफिनेशन भवता पुस्तकेषु दत्तम्। अज्भिः अव्यवहिताः हलः संयोगसंज्ञा स्युः इति। एतत् सामान्येन वयं वक्तुं शक्नुमः अज व्यवधानरहितम्, अथवा एवं वदन्तु अचः व्यवधानरहिताः हलः। हलः यतोहि बहुवचनम् अस्ति, व्यवधानं बहूनामेव मध्ये संभवति खलु, अथवा द्वयोः मध्ये। दो के बीच में व्यवधान हो सकता है अथवा बहुतों के बीच में। तो इसमें हमने सामान्य न बहुवचन का प्रयोग किया है। अचः व्यवधान रहिताः हलः संयोग संज्ञः। संयोग संज्ञाः स्युः। संज्ञा शब्द का बहुवचन यहाँ पे किया है। संयोग संज्ञाः भवन्ति। संयोग संज्ञक होते हैं कौन? अच से अव्यवहित हल, बहुत सारे हल। अच से अचः व्यवधान रहिताः, अच के व्यवधान से रहित हल वर्ण संयोग संज्ञक होते हैं। इदानीं स्पष्टं वा? भगिनी, हलयोः व्यवधानं नास्ति चेत् संयोगः इति वक्तुं शक्नुमः वा? इत्युक्ते मध्ये व्यवधानं नास्ति चेत् संयोगः। आम्, तथापि वक्तुं शक्नुमः। किन्तु किम् अस्ति, एतत् हल अच इति वर्णस्य भेदद्वयम्। हल अच इति भेदेन वर्णः द्विधा सामान्येन। अतः अचः व्यवधानम् अत्र स्पष्टीकृतम्। एवमपि वक्तुं शक्नुमः यत् हलयोः मध्ये यदा व्यवधानं न भवति तदा संयोगसंज्ञा भवति। किन्तु आं वदन्तु। सूत्रमस्ति हलो अनन्तराः संयोगः। जी, तस्मै कुतः अच् आगतम्? एतत् प्रायः एतत् अहं पश्यामि किञ्चित्। अत्र प्रायः पूर्वं सूत्रं किमपि भवतु अस्माकं, ततः एव अचः अनुवृत्तिः स्यात्। वदामि अहं क्षणम्। एतत् पश्यन्तु, सूत्रमपि भवितुम् अर्हति, किन्तु सामान्येन किम् अस्ति, अत्र सूत्रेण प्रायः अनुवृत्तिः न जायमाना अस्ति। एकं क्षणम्, अहम् अष्टाध्यायीम् आनयामि किञ्चित्, भवन्तः तिष्ठन्तु। पुनः अहम् एतत् कन्फर्म् कृत्वा पश्यामि। अष्टाध्यायी कहाँ है? अनुवृत्ति संयोग में तो आज का आक्षेप ही होता है, सामान्यतया ही अनुवृत्ति नहीं आती है ना। एक अष्टाध्यायी दे देते हैं। एतत् किम् अस्ति इत्युक्ते अस्माकं एक साथ का सूत्र है ना, इतः पूर्वम् अस्ति वृद्धिरादैच अदेङ् गुणः इको गुण वृद्धि न धातु लोप आर् धातुके किङिति च दीधि बेबिटां हलोऽनन्तरा संयोगः।
वृत्तिरादेच अधीन गुणः इको गुण वृद्धि न धातुलोपार्धातुके किमिति च दीदी। हाँ, अत्र अचः अनुवृत्तिः न आयाति यतोहि इतः पूर्वं यानि सूत्राणि तेषु अच इति पदं नास्ति। अतः एव मया उक्तं खलु एतत् इत्युक्ते एतदर्थम् एव मया उक्तं हलः व्यवधानरहितः हल वर्णः इति उक्तं खलु। तो व्यवधानरहितं हल वर्णः व्यवधानं विजातीयस्यैव भवति इति मया व्याख्यातं। नो चेत् मया साक्षात् वक्तव्यम् आसीत् यत् अस्मात् सूत्रात् अचः अनुवृत्तिः आयाति, किन्तु अत्र अनुवृत्तिः न आयाति। अपि च व्यवधानरहितं तदा एव भवितुम् अर्हति हल वर्णः यदा विजातीयः कश्चन न तिष्ठेत्। पुनः हल अपेक्षया विजातीयः अच वर्णः एव। वर्णस्य भेदद्वयम् इति मया ज्ञापितं खलु। तो वर्णस्य भेदद्वयम्, एक हल वर्ण होता है, दूसरा अच वर्ण होता है। तो हल तो सजातीय है, उसके विजातीय कौन बचता है? अच। तो अच का ही व्यवधान वहां लिया जाएगा, है ना। इसीलिए स्पष्टता के लिए सूत्रम नास्ति मया उक्तम। हाँ, तो अच के व्यवधान से रहित इसलिए कहा है क्योंकि अच हल का विजातीय है। एतदर्थं कुतश्चित् अपि अचः अनुवृत्तिः न आयाति, अत्र आक्षेपः भवति। अस्तु, अन्यः प्रश्नः? जी, पूर्वमहम् अष्टाध्यायीम् अन्वेष्टुं गतवती, किन्तु तत् किम् आसीत्, एतत् सूत्रं पूर्वमेव अस्ति, तत्तु स्मर्यते प्रायः। अस्तु, अनन्तरम् अस्माकं संज्ञा अस्ति पदसंज्ञा। का संज्ञा अस्ति? पदसंज्ञा। इदानीं वयं व्याकरणस्य आरम्भं कुर्मः खलु, संज्ञा प्रकरणं चलति। तो अन्ते पदसंज्ञा अपि दर्शिता एव, यतोहि पदानामेव निर्माणम् अस्माभिः करिष्यते। एतेषां संज्ञानाम् उपयोगेन अस्माभिः किं करिष्यते? पदनिर्माणमेव करिष्यते। अतः अग्रिमस्य प्रकरणस्य उपक्रमं करोति अत्र वरदराजाचार्यः। कया संज्ञया? पदसंज्ञया। का संज्ञा अस्ति? पदसंज्ञा। पदम्। पदसंज्ञा विधायकं सूत्रं भवति सुप्तिङन्तं पदम्। सुप्तिङन्तं पदम्। किं सूत्रमस्ति? सुप्तिङन्तं पदम्। अत्र पदद्वयमेव, सुप्तिङन्तम् इति एकं पदं, पदम् इति अपरं पदं। सुप्तिङन्तम् इति अपि प्रथमान्तं पदं भवति, पदम् इति अपि प्रथमान्तं पदं भवति। अत्रापि कानिचन पदानि अन्तर्भूतानि सन्ति। किं किम् अस्ति अत्र? सुप् अस्ति। किं किम् अस्ति? सुप्, तिङ्, अन्त। सुप् च तिङ् च इति सुप्तिङौ। अत्रापि कीदृशः द्वन्द्वसमासः? वदन्तु कृपया। अत्र किम्? शोभनम्। सुप् च तिङ् च इति सुप्तिङौ इति इतरेतर योग द्वन्द्वसमासः भवति अत्र। सुप् च तिङ् च सुप्तिङौ, एतत् इतरेतर योग द्वन्द्वसमासः। पुनः सुप्तिङौ अन्ते येषाम्, अन्ते यस्य एवं वक्तुं शक्नुमः। सुप्तिङन्तौ अन्ते यस्य सः सुप्तिङन्तम्। सुप्तिङौ अन्ते यस्य इति सुप्तिङन्तम् इति वक्तुं शक्नुमः। अत्र बहुव्रीहि समासः। का समासः? बहुव्रीहि समासः। एतत् कश्चन क्लेशः इदानीं अनुभूतः स्यात्। समासानां मध्ये चर्चा, पुनः सन्धेः चर्चा। एतदर्थं करोमि, यदा भवन्तः समासप्रकरणं पठिष्यन्ति खलु, तदा एतद् उदाहरणं स्मृतं भविष्यति यत् अस्तु बहुव्रीहेः तदुदाहरणं पठितमासीत्, एतत् इतरेतर योगद्वन्द्वस्य तदुदाहरणम् आसीत्। अस्तु, सुप्तिङौ अन्ते यस्य तत् किं भवति? सुप्तिङन्तम्। अत्र एकः नियमः अस्ति द्वन्द्वान्ते, अर्थात् अत्र द्वन्द्वसमासः अस्ति खलु।
एवं तु भवति द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते, किन्तु अत्र कश्चन अंशः उपयुज्यते चेत् द्वन्द्वान्ते श्रूयमाणं पदं, द्वंद्व समास के अंत में सुना जाने वाला पद प्रत्येक से संबद्ध होता है, इसलिए अंत पद का सुप के साथ भी संबंध होता है और अंत पद का तिंग के साथ भी संबंध होता है। तो एवं प्रकारेण अस्माकं अर्थः भवति सुबन्तं सुप अन्तं, सुप अन्तं एवं आयाति अस्माकं अर्थः कः आयाति सुप अन्तं और तिंग तिंग अंतम। तेन सुप अंतम इति वयं सन्धि कुर्मः चेत् सुबन्तं इति निष्पद्यते। किं रूपं भवति सुबन्तं। तो सुबन्तं पदं तिङन्तं पदं इत्येवं पद संज्ञा क्रियते। तो सुबन्तं पदं तिङन्तं पदम् इति सूत्रार्थः। एतस्यैव मेलनं कृत्वा एवम् उच्यते सुबन्तं तिङन्तं च पदम् इति वयं वक्तुं शक्नुमः। अयमेव अर्थः अत्र पुस्तकेऽपि लिखितं सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति। यतोहि पदसंज्ञा अस्ति अतः पदसंज्ञं स्यात्। किं पदं लिखितं पदसंज्ञं स्यात्। एषः सुबन्तं पदसंज्ञं स्यात्, तिङन्तं पदसंज्ञं स्यात्। ये हमारा सूत्रार्थ होता है। इसी को हम मिलाकर क्या कह सकते हैं सुबन्त और तिङन्त पदसंज्ञक होते हैं। इदानीं सुप इति नूतनः खण्डः पुनः तिङ इति नूतनः खण्डः अस्माकं कृते। तो सुप का भवति पुनः तिङ के भवन्ति इति वयं पश्यामः। एतस्य सामान्यः परिचयः मया इदानीं दास्यते, पुनः अग्रे चलिष्यामः। सुप जो है ये शब्द बनाने के लिए प्रत्यय है। सुप क्या है शब्द निर्माणाय ये प्रत्ययाः उपयुज्यन्ते ते प्रायः सुप इति उच्यन्ते। शब्द इत्युक्ते पुनः क्रिया निर्माणाय इत्युक्ते कारक निर्माणाय यः प्रत्ययः प्रयुज्यते सः सुप इति वक्तुं शक्नुमः। सामान्येन विशेष नियमः तत्र तत्र भवति, तत्र तत्र आयास्यति, किन्तु सामान्येन वयं वक्तुं शक्नुमः यत् कारक पदानां निर्माणाय ये प्रत्ययाः उपयुज्यन्ते ते सुप प्रत्ययाः, पुनः क्रियापदानां निर्माणाय ये प्रत्ययाः उपयुज्यन्ते ते तिङ् प्रत्ययाः भवन्ति। तो सुप प्रत्यय 21 होते हैं। इदानीं अहं किञ्चित् उच्चार्य एव वदामि, पुनः यदा सूत्रम् आयास्यति तदा अत्र अस्य विवेचनं द्रक्ष्यामः वयं। तो सु औजस् अम् औक्षस् ताभ्यां भिष् ङेभ्यां भ्यस् ङसिभ्यां भ्यस् ङस् ओस् आम् ङि ओस् सुप्। एवं प्रकारेण 21 सुप प्रत्ययाः। सुप प्रत्यय कितने हैं हमारे 21 है। ये 21 प्रत्यय, जैसे हम रामः कहते हैं ना, तो रामः में सुप प्रत्यय है। सुप प्रत्यय को ही फिर प्रक्रिया करके विसर्ग होके फिर रामः ये पद बनता है। जैसे राम है, विद्यालय है, बालकम है, बालकाय है, ये सब जो शब्द रूप हमको दिखते हैं ये सब सुबंत रूप होते हैं, इसीलिए इनको पद कहते हैं, क्योंकि हमारे पास पद संज्ञा करने वाला सूत्र है। सुबंत की पद संज्ञा होती है। ये कौन सा सूत्र कहता है सुबंतम तिङन्तं सुप तिङन्तं पदम। ये सूत्र दो अंशों को उपस्थापित करता है। सुबंत की पद संज्ञा होती है और तिङन्त की पद संज्ञा होती है। तो सुबंत की इसीलिए पद संज्ञा होती है। रामः ये सुबंत है और इसकी पद संज्ञा सुप्तिङन्तं पदम से हो गई, इसलिए रामः ये पद है, ये हमने कह दिया। बीच का अंश हम हटा देते हैं कि रामः ये सुबंत है और सुबंत की पद संज्ञा होती है, इसलिए रामः इसको पद कह देते हैं। तथा तिङ प्रत्यय जो है ये 18 है। तो इसमें 18 जो है नौनों के दो
ग्रुप हैं, एक तरह से आप बस ये समझ लीजिए। अभी बाद में जब इनकी चर्चा आएगी तो हम अच्छे से समझेंगे। अभी सामान्यतया हमको यही समझना है कि सुबंत की और तिङंत की पद संज्ञा होती है, लेकिन सुप और तिङ प्रत्ययों का उल्लेख इसलिए किया जा रहा है क्योंकि थोड़ा सा एक उसका आभास रहे हमको, कि हमको पता हो कि आगे इसका क्या होना है। तो तिङ प्रत्यय कितने हैं? तिङ प्रत्यय 18 हैं। तिङ प्रत्यय कितने हैं? 18 हैं। इसको हम ऐसे लिख सकते हैं 9 + 9। ये दो ग्रुप होते हैं तिङ प्रत्यय के। ये आगे जब विषय आएगा तो हम और स्पष्ट करेंगे इसको मैं एक बार कहकर सुनाना चाहूंगी। तिङ प्रत्यय कौन कौन से हैं? तिप तश झी, सिप थस थ, मिप बस मस। ये 9 का पहला खंड है। दूसरा खंड है त आताम झ, थास आथाम ध्वम, इड वहिंग महिंग। हाँ, तो यहाँ पर एक और बात ध्यान देने लायक है कि सुप में जो हमने प्रत्यय देखे सुअवजस अम औठस से लेकर नी ओस सुप, यहाँ अंतिम पहला यहाँ सु प्रत्यय है, और अंतिम जो है वो सुप प्रत्यय है। हाँ, तो इस सु से इस प तक यहाँ भी प्रत्याहार बनाया गया है। क्या किया गया है? यहाँ भी प्रत्याहार बनाया गया है, इसलिए सुप ये प्रत्याहार है। इससे 21 का ग्रहण हो जाता है। वैसे ही तिङ जो है, तिप्तस झी के ती से लेकर, तिप है ना, तिप पहला प्रत्यय है, इसके ती से लेकर इड वहिंग महिंग, कौन सा प्रत्यय है अंतिम? महिंग। इसके ङ तक, तिप के ती से लेकर महिंग के म तक यहाँ भी प्रत्याहार बनाया हुआ है। तो कौन सा प्रत्याहार बन गया? तिङ प्रत्याहार बन गया। इसीलिए कहा सुप तिङंतम पदम, सुबंत की और तिङंत की पद संज्ञा होती है। मतलब ये सुप, ये 21 प्रत्यय जिसके अंत में हो उस प्रत्यय को हम पद कहेंगे, और ये तिङ, तिङ प्रत्याहार में आने वाले जितने प्रत्यय हैं 18, वो जिसके जिसके अंत में होंगे उन सब की पद संज्ञा होगी। ठीक है, स्पष्टं वा? विषयः स्पष्टः खलु? कश्चन प्रश्नः अस्ति? कृपया पृच्छन्तु। प्रकारेण अत्र अस्माकं संज्ञा प्रकरणं समाप्तिम् एति।